ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चविंशः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे तत्र वयम् आदेशप्रत्यययोः इति सूत्रगतं विचारं कृतवन्तः। विशेषेण तत्र आदेशप्रत्यययोः इति एकापि षष्ठी अर्थद्वयम् आवहति। आदेशविषये तु अभेदार्थिका, प्रत्ययविषये तु अवयवार्थिका। अतएव आदेशः यः सकारः, एवं खलु, अपि च प्रत्ययावयवश्च यः सकारः, तस्य सकारस्य इणकवर्गाभ्यां परतः षत्वं भवति इति अस्माभिः तत्र दृष्टम्। यदि तु तत्र आदेशविषये अपि अवयवत्वं स्वीक्रियेत तर्हि तु तिस्रादेशसन्दर्भे अपि तिस्रादेशः यः, तस्य यः अवयवभूतः सकारः, तस्यापि तत्र षत्वं स्यात् इत्याद्यनिष्टापत्तयः अपि अस्माभिः तत्र चर्चिताः दृष्टाः। ततः परं तत्रैव रामेषु इति रूपस्य सिद्धिरपि अस्माभिः कृता। तत्र रामसु एत्वं रामेषु, ततश्च तत्र षत्वं विहितं। प्रत्ययः सु इति तत्र भवति, तस्य अवयवभूतः यः सकारः, तस्य सकारस्य षत्वं भवति, सः इणः परतः अस्ति इति कृत्वा। ततश्च प्रत्युदाहरणानि अथवा दलप्रयोजनानि अस्माभिः तत्र सूत्रे दृष्टानि। इणकोः किं रामस्य, आदेशप्रत्यययोः किं सुपीः, सुपिसौ, सुपिसः। नाम इणकोः इति एतदर्थमुक्तं, रामस्य इत्यत्र षत्वं न स्यात्। आदेशप्रत्यययोः इति सूत्रम् एतदर्थमुक्तं, यत्र अयं सकारः आदेशोऽपि नास्ति, प्रत्ययावयवोऽपि नास्ति, तत्र विद्यमानस्य अस्य सकारस्य इणः परतः षत्वं न स्यात्। ततः अपदान्तस्य इति किं, पदान्ते विद्यमानस्य सकारस्य षत्वं यथा न स्यात्, हरिस्तत्र इति तत्र उदाहृतम्। एवमेव कृष्णमुकुन्दादयः अन्येपि अकारान्ताः शब्दाः रामशब्दवत् साधनीयाः, साधयितुं शक्यन्ते, तत्रापि एषैव प्रक्रिया भवति इति मूले तत्र इङ्गितं कृतम्। ततः च सर्वादिगणशब्दानां विषये विशिष्टा व्यवस्था अग्रे अस्माभिः पठनीया वर्तते इति किञ्चित् तत्र आरम्भ इव अस्माभिः कृतः, नाम चर्चा मात्रम् अस्माभिः गतपाठे कृतं। सर्व आदिः प्रथमावयवः नैव, किं कथितं व्याख्यात्रा गतपाठस्य अन्ते,
नाम अन्तिमा पङ्क्तिः इत्थम् आसीत् गतपाठस्य अन्ते। अथ सर्वादिशब्देषु सर्वनामकार्यं विधास्यन् सर्वनामसंज्ञामाह इति। एवं खलु सर्वादिगणे 35 शब्दाः भवन्ति, वयं जानीमः। तत्र काचिद् विशिष्टा व्यवस्था वर्तते उक्ता। अतः तत्र सा विशिष्टा व्यवस्था यदि ज्ञातव्या सर्वनामसंज्ञाश्रिता, तर्हि आदौ सर्वनामसंज्ञा वक्तव्या इति। सर्वनामसंज्ञां विधायकं सूत्रम् उच्यते। केषां शब्दानां सर्वनामसंज्ञा भवति इति उच्यते। अतः सर्वनामसंज्ञाविधायकं सूत्रं सर्वनामसंज्ञाप्रकरणे विद्यमानं प्रथमम् इदं सूत्रं, यद्यपि अन्यानि अपि सूत्राणि अस्माभिः अग्रे पठिष्यन्ते, नाम विकल्पेन वा अथवा तत्र केषां शब्दानां सर्वनामसंज्ञा भवति इति अग्रेपि स्पष्टी भविष्यति। सद्यः सूत्रम् आरभ्यते। सर्वादीनि सर्वनामानि इति। तत्र सूत्रे द्वे पदे स्तः। सर्वादीनि द्वितीयं पदं सर्वनामानि इति भवति। प्रथमं पदं सर्वादीनि, द्वितीयं पदं सर्वनामानि इति। तत्र विग्रहः एवं भवति। सर्वः आदिः येषां तानि सर्वादीनि। नाम सर्व इति शब्दः। आदिः नाम प्रथमः अथवा प्रथमावयवभूतः। येषां शब्दस्वरूपाणां तानि शब्दस्वरूपाणि, एवं खलु, सर्वनामानि नाम सर्वनामसंज्ञकानि भवन्ति इति। नाम सर्वनाम इति काचित् संज्ञा वर्तते, एवं खलु। सा च संज्ञा अपि अन्वर्थनामा वर्तते। नाम यथा टि, घु, घि एतादृशी संज्ञा वर्तते किल, लघुलघुसंज्ञाः वर्तन्ते किल, तासां यः कोऽपि अर्थो न भवति। अस्याः तु कश्चन अर्थः वर्तते, विशिष्टः अर्थः वर्तते। सर्वेषां नामानि सर्वनामानि, अर्थात् सर्वादीनि यानि शब्दस्वरूपाणि वर्तन्ते तानि सर्वेषां नामानि भवितुमर्हन्ति। जगति तादृशः कोऽपि जडो वा चेतनो वा पशुः वा मानवो वा खगो वा यः कोऽपि अणुः वा परमाणुः वा विराट् रूपं वा यत्किमपि यद् अगोचरं गोचरं वर्तते सर्वविधस्यापि नामानि इमानि भवितुम् अर्हन्ति। इमानि शब्दस्वरूपाणि सर्वादिगणे यानि पठितानि सन्ति तानि व्याख्यातारम् अनुसरामः। कथयति सर्वः आदिः प्रथमावयवः, आदिः नाम प्रथमावयवः यानि तानि सर्वादीनि। अग्रे कथयति सर्वशब्दः स्वरूपपरः। स अ ऋ व अ इति तस्य स्वं रूपम् अत्र ग्राह्यम्। कथयति नपुंसकवशात् शब्दरूपाणि इति विशेष्यम् अध्याहार्यम्। सर्वादीनि सर्वनामानि, तर्हि कानि तानि इति चेत् शब्दस्वरूपाणि। केचन शब्दाः सन्ति, 35 सङ्ख्याकाः शब्दाः केचन वर्तन्ते, तानि शब्दस्वरूपाणि इति विशेष्यस्य अत्र अध्याहारेण
वाक्यं ज्ञेयम् अथवा सूत्रार्थः कर्तव्यः। समीचीनम्। अग्रे सर्वादीनि शब्देत्यादिना मूले उक्तं खलु सर्वादीनि शब्दस्वरूपाणि सर्वनामसंज्ञानि स्युः इति। समीचीनम्। अत्र सर्वादीनि इति पदम् अस्माभिः पठितं खलु, विगृहीतञ्च। तत्र समासविचारः अस्ति कश्चन विशिष्टः। सम्यक्। तत्र इतः अग्रे पश्यन्तु व्याख्यायां, ननु बहुव्रीहेः अन्यपदार्थत्वात्। इतः अग्रे व्याख्यायां प्रवेशः अस्माभिः करिष्यते। ततः पूर्वं किञ्चित् अत्र सरलतया विग्रहविचारं कथयामि। सः विचारः भवद्भिः श्रोतव्यः। कुतः? यतोहि व्याख्यायां केचन प्रौढाः अपि विषयाः वर्तन्ते, शास्त्रान्तरीयाः अपि विषयाः स्वीकृताः वर्तन्ते। तान् विषयान् वयम् आदौ अत्र किं वक्तुम् इष्यते विग्रहविचारविषये, कः सिद्धान्तः अत्र स्वीक्रियते, तत् किञ्चित् श्रुत्वा ततः परम् अग्रे प्रविशामः। अस्तु। यद्यपि मूले एते विचाराः न सन्ति, तथापि श्रोतव्याः। कुतः? यथा अग्रे ग्रन्थस्य मूले बहुत्र अयं विचारः उपस्थितः भविष्यति। पश्यन्तु, बहुव्रीहिसमासस्य अस्माकं सामान्यः परिचयः वर्तते, एवं किल? अन्यपदार्थप्रधानः बहुव्रीहिः भवति इति वयं जानीमः। कोऽर्थः अन्यपदार्थप्रधानः? अर्थात् बहुव्रीहिसमासे समस्यमानानि यानि पदानि भवन्ति, तेषाम् अर्थस्य वा ग्रहणं न भवति, परन्तु आभ्यां पदाभ्यां समासात् परम् अन्यस्य एव कस्यचित् पदार्थस्य बोधो भवति अथवा बोधः कार्यते। पीतानि अम्बराणि यस्य, सः पीताम्बरः कश्चन अपरः विष्णुः अथवा अन्यः कश्चन जनः येन पीतानि अम्बराणि अर्थात् पीतानि वासांसि वस्त्राणि वा धृतानि भवन्ति इति वयं जानीमः। अर्थात् समस्यमानपदानि अथवा समासघटकानि पदानि, तेषां ग्रहणम् अत्र न भवति। पीताम्बर इत्यनेन पीतशब्दः अथवा पीतार्थः न गृहीतः भवति। कुतः? समासशक्तिकारणात्। बहुव्रीहिसमासगता काचित् शक्तिः, कश्चन शक्तिविशेषः सः। एवमेव अम्बर, तत्र उत्तरपदं किं वर्तते? अम्बर। अम्बर इति शब्दस्यापि तत्र ग्रहणं न भवति समासशक्तिकारणात्। बहुव्रीहिसमासस्य तत्र तत्र अन्यपदार्थप्रधानत्वात्। एवं खलु? तर्हि प्रकृते अपि बहुव्रीहिः एव खलु उक्तः अस्माभिः। सर्वः आदिः येषां शब्दस्वरूपाणां तानि शब्दस्वरूपाणि सर्वादीनि इति खलु उक्तम्। तथा चेत्, नाम बहुव्रीहि अन्यपदार्थप्रधानत्वं भजते खलु, तथा चेत्
तत्र सर्वशब्दस्य सर्वनामसंज्ञा न स्यात्। कुतः? यतः सर्वादीनि कानि शब्दस्वरूपाणि, तानि कति सन्ति? 35 इति वदामः। सर्व विश्व उभ उभय डतर डतम इत्यादीनि भवतु किम् इति अन्ते पठिष्यन्ते, अग्रे मूले एव परिगणयिष्यन्ते। तानि आहत्य 35 वर्तन्ते। इदानीं समस्यमानपदद्वये, नाम ययोः अत्र समासः क्रियमाणः वर्तते, तेषु एकं पदं सर्वाणि, अपरं पदम् आदीनि। सर्वाणि इत्यत्र सर्वशब्दः भवति, आदीनि इत्यत्र आदीति शब्दः भवति। नैवरिव समस्यमानपदद्वयं सर्वः आदिः येषाम्। आम्, सर्वः इति प्रथमं पदम्, आदिः इति प्रथमं पदम्, एवं वक्तव्यम्। सर्वः इत्यत्र सर्व इति शब्दः भवति, आदिः इत्यत्र आदि इति शब्दः भवति, एवं खलु? तर्हि शब्दस्वरूपाणि येषां सर्वनामसंज्ञा भवति, तानि शब्दस्वरूपाणि अत्र अन्यपदार्थपराणि, अर्थात् अन्यपदार्थत्वेन स्वीक्रियन्ते, एवं खलु? तर्हि समस्यमानपदद्वयं यद्वर्तते सर्व आदि, तेषु विद्यमानस्य सर्वशब्दस्य अन्यपदार्थत्वेन परिगणनं बोधो वा न स्यात्। कुतः? बहुव्रीहेः अन्यपदार्थप्रधानत्वात्। अत्र समस्यमानपदानाम् अन्यपदार्थे निवेशः न भवति, अन्यपदार्थस्य एव अत्र अर्थबोधो भवति। समस्यमानपदानाम् अर्थबोधो न भवति इति बहुव्रीहेः नियमः अस्माभिः श्रुतः स्यात्, पूर्वं सामान्येन पठितः स्यात्, कश्चन तत्र अस्माकं परिचयः स्यादेव। नास्ति चेदपि मया उदाहरणमेकम् उदाहृतं पीताम्बरित्यादिषु। तर्हि प्रकृते सर्वशब्दस्तु स्वयं समस्यमानपदयोः अन्यतरः। तर्हि तस्य तेषु शब्दस्वरूपेषु अन्तर्भावः न स्यात्, येषां शब्दस्वरूपाणां सर्व इति शब्दः आदिः वर्तते, अपि च येषां शब्दस्वरूपाणां सर्वनामसंज्ञा इति उच्यमानं वर्तते, एवं खलु? तथा चेत् सर्वादिगणे चतुस्त्रिंशतः शब्दानामेव परिगणनं स्यात्, सर्वशब्दस्य न स्यात्। विश्व उभ उभय डतर डतम इत्यतः आरभ्य विश्वशब्दादारभ्य एव परिगणनं स्यात्। तथा चेत् सर्वशब्दस्य सर्वनामसंज्ञा न स्यात्। तथा चेत् सर्वशब्दम् आदाय यानि सर्वनामकार्याणि विधीयन्ते, जसषि ङिङो स्मात् स्मिनो सर्वनाम अस्मै इत्यादीनि, अतएव सर्वे, सर्वस्मै, सर्वस्मिन्, सर्वेषाम् इत्यादीनि रूपाणि भिन्नानि दृश्यन्ते सामान्यस्य अकारान्तस्य रामादिशब्दस्य अपेक्षया, एवं खलु? तर्हि प्रकृते तत्र सर्वशब्दस्य सर्वनामसंज्ञायाः अप्राप्तिः जायमाना वर्तते बहुव्रीहिसमासस्य अन्यपदार्थप्रधानत्वात्।
एवं खलु। तर्हि कथम् अत्र सर्वशब्दस्य अपि सर्वनामसंज्ञा स्यात् इति एतावता तु पूर्वपक्षः उपस्थाप्यते। तस्य समाधानं करिष्यते। इदानीम् एतावन्तं पूर्वपक्षं मनसि संस्थाप्य अस्य समाधानमपि शृणुमः। यद्यपि व्याख्यात्रापि कथयिष्यते, परन्तु सरलतया तत्समाधानमपि बुद्धौ स्थापयामः। तत्रोच्यते बहुव्रीहेः प्रकारद्वयम् अस्ति। शास्त्रे बहुव्रीहेः प्रकारद्वयम् अभिमतं वर्तते। किम्? तद्गुणसंविज्ञानः बहुव्रीहिः, अतद्गुणसंविज्ञानः बहुव्रीहिः च। अनयोः विषये किञ्चित् अस्माभिः ज्ञातव्यं वर्तते। तद्गुणसंविज्ञानबहुव्रीहिविषये यदि अस्माभिः ज्ञातं तदा अतद्गुणसंविज्ञानबहुव्रीहेः विषये तु स्वतः एव ज्ञातं भविष्यति। सम्यक्। तद्गुणसंविज्ञानबहुव्रीहिः, तस्य अर्थः कः? तदपि किञ्चित् सरलतया अवगन्तुं यत्नं कुर्मः। तद्गुणसंविज्ञानः कः? बहुव्रीहिः। तत्र विग्रहः उच्यते, तस्य, तच्छब्देन अत्र किं ग्राह्यं? समासे प्रयुक्तः यः शब्दः, समासकरणार्थं प्रयुक्तः यः शब्दः, तस्य, यथा सर्व आदि इत्यत्र सर्व इति शब्दोऽपि प्रयुक्तः वर्तते, आदि इति शब्दोऽपि प्रयुक्तः वर्तते, परन्तु उभयोः मध्ये अस्माकं चर्चा प्रचलति सर्वशब्दस्य, अतः सर्वशब्दः ग्राह्यः। तस्य अर्थात् समासे प्रयुक्तस्य शब्दस्य संविज्ञानं, सम्यक्तया विशेषतया च ज्ञानम् अन्यपदार्थेऽपि भवति यत्र अथवा यस्मिन् बहुव्रीहौ, सः पदार्थः तद्गुणसंविज्ञानः भवति। गुणशब्देन वर्तिपदार्थः अर्थात् नाम समस्यमानं यत् पदं वर्तते तद् अत्र गृह्यते इति सरलतया भाषया लक्षणम् उच्यते। तद्गुणसंविज्ञानबहुव्रीहिः इति। अस्य वैपरीत्यं भजते अतद्गुणसंविज्ञानबहुव्रीहिः। नाम समासे प्रयुक्तस्य शब्दस्य संविज्ञानम् अथवा अर्थबोधः अन्यपदार्थत्वेन यस्मिन् बहुव्रीहौ न भवति, सः बहुव्रीहिः अतद्गुणसंविज्ञानः बहुव्रीहिः। समीचीनम्। प्रकृते तद्गुणसंविज्ञानः बहुव्रीहिः वर्तते सर्वादीनि। अत्र समस्यमानपदयोः सर्वशब्दोऽपि अन्यतरः। अतः तस्य संविज्ञानं, तस्य अर्थबोधः तत्र अन्यपदार्थत्वेनापि भवति। अतः तस्य शब्दस्वरूपाणि इति अन्यपदार्थपरकं यत् पदं वर्तते, तस्मिन् अन्यपदार्थे अस्य सर्वशब्दस्य अपि ग्रहणं भवति। एवं खलु। अतः प्रकृते सर्वशब्दः अत्र समासम् अपि प्राप्नुवन् वर्तते, अथवा समस्यमानं पदं सर्वशब्दः इत्यपि वर्तते।
अन्यपदार्थे अपि अस्य निवेशः वर्तते। अतः 35 शब्देषु सर्वशब्दस्यास्यापि ग्रहणं भवति। अतः अस्य तत्र सर्वनामसंज्ञा निर्बाधा भवति। सम्यक्। इति तद्गुणसंविज्ञानबहुव्रीहेः इदम् उत्तमम् उदाहरणम् अस्माकं पुरतः भवति। अतद्गुणसंविज्ञानविषये चित्रगुः इति उदाहरणं व्याख्याता अग्रे वदिष्यति। चित्राः गावः यस्य सः चित्रगुः। सद्यः किञ्चित् चिन्तनं तत्र कुर्मः। चित्राः गावः ये सन्ति, सः तस्य संविज्ञानं चित्रगौ न भवति। चित्रगौ अर्थात् सप्तमी मया उपयुज्यमाना वर्तते। चित्रगुशब्दः वर्तते पुंलिङ्गस्थः अथवा विशेषणानुसारं लिङ्गं। कश्चन जनः सः चित्रगुः वर्तते। कुतः? चित्राः गावः यस्य इति। तर्हि गोषु कस्यचन एकस्य अपि गोः बोधः अत्र अन्यपदार्थत्वेन न भवति। अत्र तु चित्राणां विभिन्नवर्णयुक्तानां चित्राणां गवां यः स्वामी वर्तते, कश्चन चित्रगुः, तस्य बोधः अत्र भवति। तत्र न तु चित्रा इत्यस्य बोधः भवति, न च गोः इत्यस्य बोधः भवति। अर्थात् समस्यमानपदयोः बोधः अथवा संविज्ञानं प्रकृते न भवति। अतः अयं बहुव्रीहिः अतद्गुणसंविज्ञानो बहुव्रीहिः भवति। एवं खलु? तद्गुणसंविज्ञानबहुव्रीहेः तु उदाहरणं वयं पश्यन्तः एव स्मः। इति अत्र कश्चन विचारः क्रियते समासविषये। अतः एतद् अस्माभिः अत्र बुद्धौ स्थापयितुं यत्नवद्भिर्भाव्यं। यतोहि अग्रे मया यथा पूर्वमपि उक्तम्, अग्रे तत्र बहुषु प्रकरणेषु तद्गुणसंविज्ञानबहुव्रीहिमादाय अतद्गुणसंविज्ञानबहुव्रीहिमादाय वा अस्माभिः विमर्शः क्रियते। मूले एव साक्षात् तादृश्यः पङ्क्तयः उपस्थिताः भविष्यन्ति। समीचीनम्। इति अयं तत्र सरलतया मया कश्चन विषयः अत्र उपस्थापितः अथवा एतं विषयम् उपस्थापयितुं यत्नः कृतः। इदानीं वयम् एतमेव विचारं व्याख्यातुः विशिष्टेन उपस्थापनेन अपि शृणुमः। सः कथम् एतं विचारम् उपस्थापयन्नस्ति, तस्य शब्दाः प्रकृतस्थले कदाचित् अस्माभिः प्रौढाः अनुभूयेरन्, परन्तु मुख्यः विषयः अवगतः खलु। अतः तस्य विषयः निश्चयेन अत्र भवन्तः, नाम एतमेव कथयन्नस्ति विषयं सः, परन्तु विशिष्टैः शब्दैः, विशिष्टप्रमाणान्तरैः, विशिष्टनिर्दर्शनान्तरैश्च सः एतं विषयम् अत्र उपस्थापयन्नस्ति। अतः यावत् शक्यं तदपि सरलतया वक्तुं यत्नं करोमि। अन्यथा एतावत्पर्यन्तं यदवगतं तत्तु अस्माभिः बुद्धौ स्थापनीयमेव। आयान्तु व्याख्यानं प्रति। किं कथयति? ननु बहुव्रीहेः अन्यपदार्थप्रधानत्वात् सर्वशब्दस्य च समासवर्तिपदार्थत्वात्, समासे वर्तते यत्पदं तत् समासवर्तिपदं
अथवा समस्यमानं पदं, तस्य अर्थः समासवर्तिपदार्थः, समासवर्तिपदार्थत्वात्, समासवर्तिपदार्थस्य भावः समासवर्तिपदार्थत्वं, तस्मात् समासवर्तिपदार्थत्वात् किमपि नास्ति। अस्य अयम् एव अर्थः, नाम सर्वशब्दः समस्यमानपदेषु अन्यतमः वर्तते, समस्यमानपदयोः अनयोः अन्यतरः वर्तते। कथयति अन्यपदार्थत्वाभावात्, एवं खलु। नाम बहुव्रीहि समासः यः भवति तस्य अन्यपदार्थे तु निवेशः न भवति, नाम एषः पूर्वपक्षः उपस्थाप्यमानः वर्तते व्याख्यात्र। सः तु अन्यपदार्थप्रधानः भवति। तत्र तु तन्नाम समस्यमानपदस्य अर्थस्य अथवा तस्य पदस्य अन्यपदार्थे निवेशः न भवति, अत एव उच्यते अन्यपदार्थप्रधानः बहुव्रीहिः। कथयति अन्यपदार्थत्व अभावात्, नाम अस्य अन्यपदार्थत्वं नास्ति। कस्य? सर्वशब्दस्य अन्यपदार्थत्वस्य अस्य अभावः वर्तते। कथयति विश्वादिशब्दानामेव द्वितीयः शब्दः भवति विश्वशब्दः, ततः उभय डतर डतम इत्यादयः अन्येपि शब्दाः तत्र अग्रे सन्ति, एवं खलु। कथयति विश्वादिशब्दानामेव सर्वादिशब्देन बहुव्रीहिणा अवगमात्, तर्हि सर्वशब्देन प्रकृते विश्वादयः एव गृहीताः स्युः, परन्तु स्वयं सर्वशब्दस्तु न गृहीतः स्यात्। बहुव्रीहिणा अवगमात् सर्वनामसंज्ञा स्यात्, नाम विश्वादिनामेव 34 शब्दानां सर्वनामसंज्ञा स्यात्। सर्वशब्दस्य तु न स्यात्, यथा अन्यपदार्थे तस्य निवेशः भवितुं नार्हति। तदेव कथयति अग्रे, न तु सर्वशब्दस्यापि इति चेत् उच्यते। अत्र समाधानम् उच्यते। एतावता पूर्वपक्षः अत्र उपस्थापितः, इदानीं समाधानम् उच्यते। किं तदग्रे कथयति। सर्वः आदिः यस्य समुदायस्य इति विग्रहः, नाम कश्चन समुदायविशेषः। कः समुदायः? सर्वादिगणानां कश्चन समुदायः वर्तते। 35 शब्दानां कश्चन अत्र समुदायः वर्तते। कथयति समुदायस्य इति विग्रहः सर्वशब्दघटितः समुदायः समासार्थः, एवं खलु। सर्वशब्दघटितः शब्दः अपि तस्मिन् समुदाये अन्तर्भवति। स च समुदायः समासार्थः वर्तते, नाम सर्वशब्दः यः स्वीकृतः वर्तते तेन यः समुदायः बोध्यमानः वर्तते सः समुदायः प्रकृते समासार्थः वर्तते, नाम समासेन प्रकृते तस्य समुदायस्यापि ग्रहणं भविष्यति। सर्वशब्देन सह समासः गृहीतः भविष्यति, अतः एषः समुदायः सर्वशब्दघटितः वर्तते। अस्य समग्रस्यापि समुदायस्य बोधः वा ग्रहणं वा एतेन सर्वशब्देन कार्यते इति भावः। सम्यक् अग्रे कथयति समुदाये च प्रवर्तमाना सर्वनामसंज्ञा, एवं खलु। समुदाये सर्वनामसंज्ञा खलु उच्यते। क्वचिदपि अप्रयुज्यमाने तस्मिन्, नाम तस्मिन् समुदाये यदि क्वचिदपि सः सर्वशब्दः न प्रयुज्यते, नाम तस्मिन् अप्रयुज्यमाने, कथयति वैयर्थ्यात् आनर्थक्यात् तदङ्गेषु इति न्यायेन, एवं खलु। यदि तत्र सर्वशब्दस्य अप्रयुज्यमानत्वमेव स्यात्, तस्य प्रयोगः एव, नाम संज्ञायां निवेश एव अस्य न स्यात्, तर्हि वैयर्थ्यात् आनर्थक्यात्
तदङ्गेषु इति न्यायेन, तस्य न्यायस्य विषये वदिष्यामि, तदङ्गेषु इति न्यायेन अवयवेषु अवतरन्ति, नाम अवयवेषु सा संज्ञा अवतरन्ति, अविशेषात् सर्वशब्दे अपि भवति। सर्वशब्दः यः वर्तते तस्य तस्मिन् सर्वशब्दे अपि भवति, तत्र कश्चन न्यायः आश्रीयते। न्यायः वर्तते आनर्थक्यात् तदङ्गेषु इति। यद्यपि इदं मीमांसाशास्त्रस्य सूत्रं भवति, परन्तु तद् मीमांसाशास्त्रस्य सूत्रम् आदाय प्रकृतिसङ्गतिं कृतवान् अस्ति एषः ग्रन्थकारः। भवन्तः तत्त्वबोधिन्याम् एकं पङ्क्तिं यदि द्रष्टुं शक्नुवन्ति तर्हि तत् पश्यन्तु। तत्र किम् उक्तं, तां पङ्क्तिमेव साक्षात् पठन्नस्मि। तस्य समुदायस्य, एवं खलु, नाम यस्य समुदायस्य आदौ वर्तते, युगपल्लक्ष्ये प्रयोगाभावात् आनर्थक्यात् तदङ्गेषु इति न्यायेन तद् अवयवेषु प्रवर्तमाना सर्वनामसंज्ञा अविशेषात् सर्वशब्देऽपि प्रवर्तते इति युक्तं तद्गुणसंविज्ञानत्वं। नाम तद्गुणसंविज्ञानत्वस्य बोधनाय अथवा तद्गुणसंविज्ञानत्वस्य प्रतिपादनाय तत्र मीमांसाशास्त्रस्य एकं सूत्रं न्यायत्वेन गृहीतं वर्तते। सम्यक्। अहं मीमांसाशास्त्रस्य तत्सूत्रं तस्य सन्दर्भं च आदाय किञ्चिद् अत्र वक्तुमुत्सहे। यद्यपि मीमांसाशास्त्रस्य अनध्ययनत्वात् तत्र किमपि वक्तव्यम् इति कृत्वा मम अधिकारः नाम योग्यतादृष्ट्या अधिकारः न स्यात्, तथापि प्रकृते सः न्यायः व्याख्यात्रात् चर्च्यमानः वर्तते इति कृत्वा तस्य सन्दर्भो वा अस्माभिः ईषद् ज्ञातः भवतु। तथापि शास्त्रकाराः मिथशास्त्राणां निदर्शनं प्रदाय स्वस्वशास्त्रस्य व्याख्यानं कुर्वन्ति इत्यपि अस्माकं किञ्चित् परिचयः भवतु। तत्र मीमांसादर्शने, मीमांसायां, कर्ममीमांसायां जैमिनिसूत्राणि किल वर्तन्ते। जैमिनिसूत्रेषु तृतीयाध्यायस्य प्रथमपादस्य 17 इदं सूत्रं भवति। क्वचित् 18 पाठभेदेन, क्वचित् 18 सूत्रं भवति, क्वचित् 17 सूत्रं भवति। किम्? आनर्थक्यात् तदङ्गेषु इति। येन अस्य सूत्रस्य विस्तरेण बोधः यदि कर्तव्यः तर्हि तु तत्र शाबरभाष्यसहितं मीमांसादर्शनम् अस्माभिः द्रष्टव्यं। सम्यक्। तत्र तस्य सामान्येन अर्थं कथयामि, ततः अत्रापि सामान्येन एव समन्वयार्थम् अहं प्रयतिष्ये। विशेषस्तु मीमांसादर्शने एव द्रष्टव्यः। अस्तु। आनर्थक्यात् तदङ्गेषु, तत्र यदि पूर्वप्रकरणस्य कः प्रसङ्गः वर्तते, कः प्रसङ्गः यदि प्रचलति, तदनुसारं वयम् एतस्य सूत्रस्य अर्थं पूर्णतया अवगन्तुं शक्नुयाम। तत्र आनर्थक्यात् अर्थात् प्रधानकर्मणि कस्यचन विधेः आनर्थक्यं यदि भवति, अनर्थकत्वं यदि भवति, नाम सः विधिः विहितः, परन्तु कस्मिंश्चित् प्रधाने कर्मणि सः विधिः यदि अनर्थकः जायेत तर्हि तस्य अनर्थकत्वात् तत्र सूत्रे उत्तरपदं द्वितीयं पदं वर्तते तदङ्गेषु। तस्य अङ्गानि तदङ्गानि, तेषु तदङ्गेषु इति तस्य विग्रहः कर्तव्यः मीमांसासूत्रे विद्यमानस्य उत्तरपदस्य। तर्हि किमुक्तं? प्रधाने कर्मणि पूर्वं विहितस्य कस्यचित् विहितस्य विधेः अनर्थक्यं यदि भवति तर्हि तस्य प्रधानकर्मणः
अङ्गभूतानि यानि कर्माणि वर्तन्ते अन्यानि तेषु कर्मसु तस्य आनर्थक्यं प्राप्तस्य विधेः विधानम् अवगन्तव्यं भवति इति। तत्र वाजपेय यागे यः सोमयागविशेषः भवति तस्मिन् यूपस्य यत्किमपि प्रयोगं न भवति, परन्तु तस्य अङ्गभूतः यः पशुयागः वर्तते तस्मिन् पशुयागे पशोः बन्धनार्थं तस्य यूपस्यापि प्रयोगः क्रियते। यद्यपि तस्य यूपस्य तत्र तथा विशिष्य प्रयोजनं किमपि नास्ति। यूपः नाम स्तम्भविशेषः इति। यदि वयं मीमांसाप्रकरणे तत्रत्यं सन्दर्भं पश्यामः तदा ज्ञायते। सम्यक्। तर्हि तद्यागे सः यूपः अनर्थकः, आनर्थक्यं भजते, परन्तु तस्य नाम सोमयागविशेषेषु तत्र सोमयागे सोमयागत्वे तत्र पशुयागसन्दर्भे अवान्तरयागः, पशुयागसन्दर्भे पशोः बन्धनाय। पुरा पशुयागेषु उत्तमाः पशवः यज्ञानां सम्पादनाय यज्ञे आनीयन्ते स्म। तेषां तत्र आलम्बनम् अर्थात् तेषां स्पर्शः क्रियते स्म। यथा गौः अस्ति, छागः अस्ति, मेषः अस्ति, तेषां स्पर्शः कुतः? यतः पशूनां स्पर्शेन केचन पशवः तथा उत्तमाः भवन्ति। तेषां स्पर्शमात्रेण एव अस्मासु कस्यचन उत्तमस्य भावस्य उत्पत्तिः भवति। आधुनिकाः वैज्ञानिकाः यथा कथयन्ति किं, यदि वयं गां परितः प्रतिदिनं उपविशामः अथवा प्रतिदिनं गां परितः दिवसे सकृद्वा गच्छामः, अस्माकं भारतीया गौः या भवति तस्याः स्पर्शम् अपि यदि कुर्मः तर्हि तस्याः शरीरात् तादृशः वायुः निर्गच्छति, तादृशाः अणवः सर्वदा प्रवाहमानः निर्गच्छन्तः भवन्ति, येषां सेवनेन अस्माकम् एव शरीरस्य रोगप्रतिरोधकशक्तेः विकासः भवति। अपि च वैज्ञानिकाः तु एतावदपि वदन्ति, गौः सर्वदा प्राणवायुमेव त्यजति। तथा उपयोगिनः पशवः तत्र यज्ञस्य वातावरणं तेषाम् उपस्थित्या शुद्धं भवतु इति एतदर्थं तत्र आनीयन्ते स्म। तर्हि तादृशयागानां साफल्यं भवतु इति। आम्, पशुयागे पशुः कर्त्यते स्म, तस्य शरीरहानिः क्रियते, तस्य अङ्गानि कर्तयित्वा यज्ञादिकं क्रियते स्म इति तु न मन्तव्यं। सोऽपि कश्चन विचारः वर्तते, परन्तु वैदिकैः शुद्धैः वैदिकैः सः सिद्धान्तः नाङ्गीकर्तव्यः। तत्र केचन कुर्वन्ति, परन्तु अस्माकं वैदिकः सिद्धान्तः सः न च तथा वेदः कश्चन क्वापि तथा ब्रवीति। अस्तु, सः पक्षः भिन्नः। तादृशाः अपि विषयाः अस्माकम् अग्रे आगमिष्यन्ति, तत्र वयं विस्तरेण वदिष्यामः। सद्यः अत्र पुनः प्रकृतम् आगच्छामः। तर्हि यथा आनर्थक्या तदङ्गेषु इति न्यायेन यूपस्य पशुयागादिषु आनर्थक्यं भवति, तथापि तस्य तत्र पशोः बन्धननिमित्तं किञ्चन प्रयोजनं स्वीक्रियते। तद्वत् प्रकृते अपि नाम सर्वशब्दः अन्यपदार्थप्रधानत्वात् नाम बहुव्रीहेः अन्यपदार्थप्रधानत्वात् तत्र बहुव्रीहौ कस्याश्चित् शक्तेः सामर्थ्यात् सर्वादिगणे सर्वशब्दस्य ग्रहणं न स्यात्। तेन सः सर्वशब्दः अनर्थकः खलु स्यात् इति चेत् तथा न।
आनर्थक्या तदङ्गेषु इति न्यायं पुरस्कृत्य प्रकृते तद्गुणसंविज्ञानत्वं प्रतिपाद्यते। नाम अयं न्यायः तत्र प्रमाणरूपः भवति तद्गुणसंविज्ञानार्थे तद्गुणसंविज्ञानार्थस्य ग्रहणे। एवं खलु? अतः प्रकृते सर्वशब्दः यः वर्तते तस्यापि ग्रहणं भवति। अपि च अपरः अपि पक्षः तत्र उक्तः एव, अतद्गुणसंविज्ञानः बहुव्रीहिः अपि भवति। तस्य विषये च अग्रे चर्चा करिष्यते। एतावत् श्रुत्वा, नाम एतं न्यायं किञ्चित् श्रुत्वा पुनः एतां पङ्क्तिं यदि पठेम, कदाचित् काचित् स्पष्टता अत्र पुनः भवतां मनस्सु जायेत। पश्यन्तु, समुदाये च प्रवर्तमाना सर्वनामसंज्ञा क्वचिदपि अप्रयुज्यमाने तस्मिन् वैयर्थ्यात् आनर्थक्यात् तदङ्गेषु इति न्यायः यः चर्चितः इति न्यायेन अवयवेषु अवतरन्ति। नाम तस्य विश्वादयः 34 शब्दाः ये अन्ये वर्तन्ते। अविशेषात् सर्वशब्दे अपि भवति। नाम सर्वशब्दोऽपि तत्र गृह्यते एव, तस्यापि प्रयोजनं गृह्यते एव, तस्यापि तत्र ग्रहणं भवत्येव। सम्यक्। अग्रे किं कथयति पश्यन्तु। एवञ्च अत्र सर्वशब्दस्य स्वरूपेण वर्तिपदार्थता। स्वरूपेण वर्ति नाम सः वर्तते समस्यमानपदेषु अन्यतरः, अतः तस्य वर्तिपदार्थता वर्तते तत्र। सम्यक्। नाम समस्यमानपदेषु अपि सः वर्तते। कथयति? समुदायरूपेण तु अन्यपदार्थप्रवेशः, उभयत्र पात्रत्वं भजते एषः सर्वशब्दः इत्यर्थः। एवं किल? नाम समस्यमानपदयोः अपि अस्य अन्तर्भावः वर्तते। अपि च तत्र अन्यपदार्थे अपि अस्य निवेशः वर्तते। अग्रे पुनः कञ्चन पक्षम् उपस्थाय तस्य समाधानं करोति, तदपि सामान्येन शृणुमः। न च समुदायस्य अन्यपदार्थत्वे। एवं खलु? समुदायस्य तु अन्यपदार्थत्वं वर्तते। सर्वादीनिति बहुवचनानुपपत्तिः। भोः, समुदायः भवता गृहीतः वर्तते, तर्हि सर्वादीनीति कथं वा बहुवचनत्वम् उच्यते? सर्वादिः इत्येव एकवचनत्वमेव खलु तत्र व्यवहर्तव्यं। तर्हि कथं बहुवचनत्वं सूत्रे उच्यते इति चेत् तदेव बहुवचन अनुपपत्तिः। नाम बहुवचनस्य उपपत्तेः अभावः न शङ्क्यः। नाम अनुपपत्तिः न शङ्क्या, तस्य सिद्धिर्न जायते, तस्य उत्पत्तिः न जायते बहुवचनस्य इति न शङ्कनीयं। कथयति? सर्वशब्दघटितस्य विवक्षितावयवसङ्ख्यस्य समूहस्य अन्यपदार्थत्वात्। नाम प्रकृते यः समूहः सर्वशब्दघटितः वर्तते, नाम सर्वशब्दम् आदाय यः समूहः अत्र उच्यते, कथयति? विवक्षितावयवसङ्ख्यस्य, तस्य सर्वशब्दघटितः यः समूहः वर्तते, तस्य यः प्रत्येकम् अवयवः वर्तते, तस्य प्रत्येकम् अवयवस्य संख्यां पुरस्कृत्य, सा च बहुत्वसंख्या वर्तते, तां पुरस्कृत्य प्रकृते बहुत्वम् उच्यते इति बहुवचनमपि अत्र अक्लिष्टं नाम सिद्ध्यति। तत्रापि यः कोऽपि क्लेशः नास्ति। प्रतिशब्दं तत्र संख्या विवक्षया, बहुत्वसंख्याविवक्षया अत्र बहुत्वमपि प्रतिपाद्यते। गृहीतः स्यान्नाम तत्र समुदायः विग्रहादिषु पूर्वम्। अग्रे कथयति? उद्भूतावयवभेदः समुदायः समासार्थः। नाम यः समुदायः वर्तते सः उद्भूतावयवभेदः वर्तते। उद्भूताः अवयवाः यस्य, सः उद्भूतावयवः। उद्भूता अथवा उद्भूताः च एते अवयवाः उद्भूतावयवाः। उद्भूतावयवेन भेदः यस्य समुदायस्य, सः उद्भूतावयवभेदः समुदायः। नाम प्रत्येकम् अवयवे
प्रत्येकम् अवयवः तस्य उद्भूतः भवति, उत्पन्नः भवति, संख्याविशेषम् आदाय उत्पन्नः भवति, प्रथमः द्वितीयः एवमेव 35 तत्र जायन्ते एते। कथयति इति नाम तदेव तादृशम् उद्भूतावयवत्वेन बहुत्वसङ्ख्याञ्च आश्रित्य प्रकृते बहुत्वमपि प्रयोक्तुं शक्यते इति अभिप्रायः। समासार्थः इति कैयटोक्तेः अपि एवमेव उक्तेः अपि अयमेव अर्थः। नाम कैयटेन एषा उक्तिः या उक्ता तस्याः अपि अयमेव अर्थः। तां युक्तिम् एव आश्रित्य प्रकृते बहुत्वमपि अस्माभिः वक्तुं शक्यते इति। एवं खलु? अतः सर्वः आदिः यस्य समुदायस्य इति विग्रहम् आदाय यदस्माभिः समन्वयनं कृतम् आनर्थक्या तदङ्गेषु इति न्यायं पुरस्कृत्य तद्गुणसंविज्ञानत्वं यत् प्रतिपादितं तर्हि कथं वा बहुव्रीहित्वं स्यात् इति न शङ्कनीयं। तस्य क्षन्तव्यः कथं वा बहुवचनत्वं स्यात् इति न शङ्कनीयं। तत्र बहुवचनत्वस्य सम्पादनस्य अपि कश्चन विशिष्टः प्रकारः एवं रीत्या अनेन पथा च अवगन्तव्यः, आश्रयणीयः। समीचीनं। ततः तदेव कथ्यते अतो न बहुवचनस्य अनुपपत्तिः। अतः बहुवचनम् अत्र उत्पद्यते, बहुवचनमपि प्रयोक्तुं शक्यते इति उच्यते। सम्यक्। अग्रे कथयति तदेवं व्याख्याने हरि सर्वेषाम् इत्यादि निर्देशः प्रमाणम् इति। एवं खलु? नाम एतादृशव्याख्यानं नाम किं व्याख्यानम् एतावता कृतं? सर्वनामशब्दस्य तद्गुणसंविज्ञानबहुव्रीहिद्वारा अन्यपदार्थेऽपि सर्वशब्दस्य तद्गुण एवं सम्यगेव उक्तं मया, पुनः वदामि। सर्वनामशब्दे तद्गुणसंविज्ञानसमासग्रहणात् सर्वशब्दस्यापि तस्मिन् अन्तर्भावः भवति इति च कृत्वा सर्वशब्दः सर्वादिगणे नान्तर्भवति इति नास्ति इति सिद्धान्तस्य यत् प्रतिपादनं कर्तुं यद्व्याख्यानम् अस्माभिः आश्रितं तद्भोः पाणिनीयशास्त्रे नास्ति इति वक्तुं न शक्यते। सर्वं सूत्रकारेण ज्ञापितं वर्तते, इङ्गितमेव करोति सः, तावदेव। तस्य अभिप्रायः ज्ञातः भवति अस्माभिः, तावदेव। किं प्रमाणं? पाणिनीयं किं प्रमाणम्? अत्र कोऽपि पृच्छति यदि तद्गुणसंविज्ञानग्रहणे पाणिनीयं किं प्रमाणं? भवद्भिः मीमांसाशास्त्रमादाय किमपि निदर्शनं प्रदाय एतावता साधितं, प्रमाणं किं? पाणिनीयमपि किमपि प्रमाणमस्ति वा इति चेत् तदेव कथयति हलिसर्वेषाम् इत्यादि निर्देशः प्रमाणम्। सूत्रकारस्य हलिसर्वेषाम् इत्यत्र प्रयुक्तः प्रयोगः सर्वेषाम् इति तदेव प्रमाणमस्ति भोः। कथं प्रमाणं भवति तदपि खलु अवगन्तव्यं। तत् कथयति अग्रे किं? सर्वशब्दस्य सर्वनामत्वाभावे तु, नाम सर्वशब्दस्य यदि सर्वनामसमुज्ञैव न स्यात् तर्हि तु सर्वेषामित्यादौ सर्वनामकार्याणि सुडादीनि च न स्युः। एवं खलु? तदर्थं सर्वेषाम् इत्यस्य सामान्येन रूपसिद्धिः द्रष्टव्या, यद्यपि अत्रैव विस्तरेण अग्रे ज्ञास्यते। सर्वशब्दात् आम्, तस्य आमः सुडागमो भवति। गतपाठेऽपि चर्चितः आसीत् एषः विषयः, गतपाठे वा विगतपाठे वा, एवं किल? सुडागमः भवति, स च केन? आमि सर्वनाम्नः सुट्, सर्वनाम्नः परस्य आमः सुट् भवति इति तस्य अर्थः। तर्हि यदि सर्वशब्दस्य सर्वनामसमुज्ञैव न स्यात् तर्हि आमि परतः आमि सर्वनाम्नः सुट् इत्यनेन सूत्रेण सुडागमविधानमेव न वदेत्, परन्तु सर्वशब्दात् परतः, सर्व इति प्रथमः एव शब्दः यदादाय विचारः अत्र क्रियमाणः वर्तते, यमादाय सर्व इति शब्दात् परतः आमः सुडागमं विधाय न व्यवहरेत्।
सर्वेषां हरिसर्वेषाम् इति न वदेत्, हलिसर्वाणाम् इति रामाणाम् इति वदेत्। अतः तद्गुणसंविज्ञानबहुव्रीहिस्वीकारे नाम प्रकृतस्थले सूत्रकारस्य सर्वेषाम् इति एकं रूपं पर्याप्तं भवति प्रमाणत्वेन। एवं किल? ततः कथयति। तथा च सर्वादीन् विषयः किञ्चित् उक्तः, अग्रेपि उच्यमानः वर्तते। केचन विशिष्टाः विचाराः अग्रेपि व्याख्यात्रा क्रियमाणाः सन्ति। तथा च सर्वादीनि इति तद्गुणसंविज्ञानो बहुव्रीहिः इति। यच्च श्रोतॄणां भवतां सौकर्यार्थं पूर्वमेव मया बोधितः। तत्र सरलतया विग्रहोऽपि बोधितः। विशेषणविग्रहः नाम अर्थः स एव वयम् अत्रापि पश्यामः तं विग्रहं। कथयति तथा च सर्वादीनि इति तद्गुणसंविज्ञानो बहुव्रीहिः कथयति। तस्य नाम तद्गुणसंविज्ञानः इत्यस्य अर्थं कथयन्, विग्रहं कथयन् अस्ति। तस्य कस्य अन्यपदार्थस्य, पूर्वं मया किमुक्तं, तस्य नाम तदेव तस्य गुणस्य नाम समासे प्रयुक्तस्य शब्दस्य, तथापि विग्रहः कर्तुं शक्यते, एवमपि विग्रहः कर्तुं शक्यते। अन्ततः अर्थस्तु समानः लभ्यते। व्याख्यातुः अनुसारं विग्रहं पश्यामः। तस्य अर्थात् अन्यपदार्थस्य गुणाः अर्थात् विशेषणानि। एवं खलु, विशेषणानि नाम तानि कानि? वर्तिपदार्थरूपाणि नाम यानि समस्यमानानि वर्तन्ते, यानि पदानि अस्माभिः समासार्थं स्वीक्रियमाणानि वर्तन्ते। गुणः, गुणशब्दस्य अत्र विशेषणम् इति रूपम् इति अर्थः गृहीतः वर्तते। कुतः? बहुव्रीहौ निष्पन्नं पदम् अपि सर्वदा विशेषणपदमेव भवति। क्वचित् संज्ञा अपि भवति, परन्तु सर्वदा विशेषणत्वेन स्वीक्रियते। तत्रापि समस्यमाना यानि पदानि भवन्ति तेषु अपि विशेष्य विशेषणभावः भवति। आहत्य द्वयोः अपि योजनेन यद् रूपं निर्मितं भवति तद्रूपं तु तत्र विशेषणपदमेव भवति। पीताम्बरः कश्चन विष्णुः भवति, चित्रगुः कश्चन कृष्णः वा अथवा अन्यः वा जनः भवति। नामानि अपि भवन्ति, परन्तु संज्ञापदानि बहुव्रीहौ निष्पन्नानि अल्पानि भवन्ति। आधिक्येन विशेषणत्वेन इमानि प्रयुज्यन्ते। समीचीनं। तर्हि किं कथयति? तस्य अन्यपदार्थस्य गुणाः अर्थात् विशेषणानि। तत्र इतोपि स्पष्टतया कथयति, अर्थात् वर्तिपदार्थरूपाणि नाम ययोः पदयोः अथवा येषु पदेषु बहुव्रीहौ समासः जायमानः भवति तानि पदानि इत्यर्थः। अग्रे कथयति तेषां संविज्ञानं नाम क्रियान्वयितया विज्ञानम्। एवं खलु, नाम क्रियया सम्बन्धतया, क्रियया अन्वयित्वं तेषां भवति, सम्बन्धः कश्चन भवति। संविज्ञानं यत्र यत्र सः तद्गुणसंविज्ञानः इति। तद्गुणसंविज्ञानः इत्यत्र संहितया एव वक्तव्यं, व्याख्यायां किञ्चित् भिन्नं जातं वर्तते, अतः शिरोरेखा मेलनीया। एवं खलु, भवतां पुस्तके यदि पाठः सम्यक् तद्गुणसंविज्ञानः इति एकमेव पदं, तर्हि तदपि सम्यक् अस्तु इति व्युत्पत्तिः। एतां व्युत्पत्तिम् आदाय पुनः श्वः एकवारं चर्चां कृत्वा अग्रे गमिष्यामः। अद्यतनपाठे यावान् विषयः अस्माभिः श्रुतः तावन्तं विषयं वयं बुद्धौ स्थापयामः।
एवञ्च अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं क्रियते मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे षड्विंशः पाठः एषः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।